जय महागौरी माँ, जय माँ भगवती। आप सबको दुर्गा अष्टमी की बहुत बहुत शुभकामनाएं। आज दुर्गा अष्टमी है, माँ गौरी का दिन है और आज हम सब मिलके माँ गौरी की आराधना करेंगे, माँ भगवती की आराधना करेंगे। तो सभी सीधे बैठ जाएं। सबसे पहले हम प्रेयर करते हैं। कमर सीधी, गर्दन सीधी। यदि सभी एक बार अपना कैमरा ऑन कर लेंगे तो बहुत अच्छा लगेगा कि सब मिलके एक साथ हम माँ से प्रार्थना कर रहे हैं। Thank you. सभी एक बार कैमरा ऑन कर दें। धन्यवाद। अपने दोनों हाथ जोड़ें, आंखें बंद, कोमलता से पूरा ध्यान अपनी सांसों पे लाएं। सांसों के आवागमन को देखें। आती हुई सांस में अपने अंदर डिवाइन मदर की एनर्जी को महसूस करें। जाती हुई सांस में अपने शरीर को, मन को पूरा ढीला छोड़ दें। एक लंबी गहरी सांस भरें, पूरी छोड़ें। अब एक लंबी और गहरी सांस के साथ 3 बार ओम का उच्चारण करेंगे। लंबा गहरा सांस भरें। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर, गुरुर् साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः। अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। ॐ ह्रौं जौं सः सिद्ध गुरुवे नमो नमः। वक्रतुंड महाकाय सूर्यकोटि संप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ऐं आत्मतत्त्वं शोधयामि नमः स्वाहा। ॐ ह्रीं विद्यातत्त्वं शोधयामि नमः स्वाहा। ॐ क्लीं शिवतत्त्वं शोधयामि नमः स्वाहा। ॐ ऐं ह्रीं क्लीं सर्वतत्त्वं शोधयामि नमः स्वाहा। ॐ भू ॐ भुवः ॐ स्वः ॐ मह ॐ जन ॐ तप ॐ सत्यम ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ आप आत्मज्योति रसोऽमृतं ब्रह्म भूर्भुवः स्वः। ॐ मां भगवती के सप्तशती से सप्त श्लोक का उच्चारण करेंगे। ध्यान से सुने और उनकी एनर्जी को महसूस करें। ओम अस्य श्री दुर्गा सप्तश्लोकी स्तोत्र मंत्रस्य नारायण ऋषि अनुष्टुप छंदः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवता श्री दुर्गा प्रतीर्थ्यं सप्तश्लोकी दुर्गा पाठे विनियोगः। ओम ज्ञानी नामपि चेतांसि देवी भगवती ही सा बलादाकृष्य मोहाय महामाया पृच्छति। दुर्गे समृता हस्ति भीतिमशेषन्तो स्वस्थैः समृता मतिं मतेव शुभां ददासि। दारिद्र्य दुख भय हारिणी का तव धन्या, सर्वोपकार करणाये सदा रद्रचिता। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके, शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। शरणागतिनाथ प्रीतराण प्रायणे, सर्वस्यार्तिहरे देवी नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते, भयविस्त्राहि नो देवी दुर्गे देवी नमोस्तुते। रोगान शेषान पहंसि तुष्टा दुष्टा तु कामान सकलान भीष्टान, त्वम् आश्रितानां न विपर्णां त्वमस्तां हर्षतां प्रयान्ति। सर्वबाधा परश्मन त्रिलोकेशाखिलेश्वरी, एवमेव तव्या कार्यं संध्वरि विनाशनम्। ॐ श्री दुर्गार्पणमस्तु। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे, ॐ ग्लौं हूं क्लीं जं सः ज्वाला ज्वाला ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिणी, नमस्ते मधुमर्दनी, नमः कैटभहारिण्ये, नमस्ते महिषादिनी, नमस्ते शुम्भान्तरै च निशुम्भसुद्घातिनी, जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाय, ह्रींकारी प्रतिपालिका, क्लींकारी कामरूपिणे बीजरूपे नमोस्तुते। चामुंडा चंगाटी च यकारी वरदायिनी, विच्च चाबेदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीम धूम धुर्जटे पत्नी वाम वें वोम वाग्धीश्वरी, क्राम क्रीम क्रूम कालिका देवी, शाम शिम शुम मे शुभम कुरु। हुम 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 हुंकार रूपिणे, जम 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 जमनादिनी, भ्रम भ्रीम भ्रूम भैरवी भद्रे, भवानये ते नमो नमः। अं कं चं टं तं पं यं शं विं दुं ऐं हं क्षं तिजाग्रं तिजाग्रं त्रोट्य त्रोट्य दीप्तिं कुरु कुरु स्वाहा। पां पें पों पार्वती पूर्णा, खां खीं खों खेचरी तथा, सां सीं सूं सप्तति देव्या, मंत्र सिद्धिं कुरु स्व मे। ओम श्री दुर्गार्पणमस्तु। ओम शांति शांति शांति। दोनों हाथों को आपस में मसलें, हाथों को अपने चेहरे पे रखें, ऊर्जा को महसूस करें, आंखें खोलें, अपने हथेलियों को देखें, धरती माता को प्रणाम करें, आत्म तत्व को प्रणाम करें और अपने हाथों की ऊर्जा को सर से लेकर पांव तक पूरे शरीर पे घुमाएं। हमने मां भगवती से प्रार्थना की, उनकी स्तुति गाई। अब हम अगला स्तोत्र का पाठ करेंगे, तो आप सब ध्यान से सुने। ओम अस्य श्री अगला स्तोत्र मंत्रस्य विष्णु ऋषि अनुष्टुप छंदः श्री महालक्ष्मी देवता श्री जगदम्बा प्रतीर्थे सप्तशती पाठांगेन जपे विनियोगः। ओम नमश्चंडिकायै। मार्कंडेय उवाच। ओम जयंती मंगला काली भद्रकाली कपालिनी, दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुंडे जय भूतातिहारिणी, जय सर्वगते देवी मां कालरात्रि नमोस्तुते। मधुकैटविद्रा विविधात्री वरदे नमः, रूपं देहि जयं देहि यशो देहि द्विषो जहि। महिषासुरनिर्नास्ति भक्तानां सुखदे नमः, रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तबीजवधे देवी चंडमुंड विनाशिनी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। शुम्भस्यैव च निशुम्भस्य धूम्राक्षस्य च मर्दनी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। वनिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। अचिन्त्य रूप चरिते सर्वशत्रु विनाशिनी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। नतेभ्यः सर्वदा भक्तया चण्डिके दुरितापहे, रूपं देहि जयं देहि यशो देहि द्विषो जहि। सतुवद्भ्यो भक्तिपूर्वां त्वां चण्डिके व्याधिनाशिनी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं ते ये त्वामर्चन्ति भक्तितः, रूपं देहि जयं देहि यशो देहि द्विषो जहि। देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं, रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि द्विष्टां नाशं विदेहि बलमुच्कै, रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि देवी कल्याणं विदेहि परमाश्रियं, रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुरासुर शिरो रत्न निकृष्ट चरणे अंबिके, रूपं देहि जयं देहि यशो देहि द्विषो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनः कुरु, रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचंड दैत्य दर्पगणे चंडिके प्रणताय मे, रूपं देहि जयं देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी स्वस्वभक्तया सदा अंबिके, रूपं देहि जयं देहि यशो देहि द्विषो जहि। हिमाचल सुतानाथ संस्तुते परमेश्वरी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। इंद्राणीपति सद्भाव पूजिते परमेश्वरी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवी प्रचंड दो दंड दैत्य दर्प विनाशिनी, रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवी भक्तनोदाम दत्तानंदोदये अंबिके, रूपं देहि जयं देहि यशो देहि द्विषो जहि। पत्नी मनोरमा देहि मनोवृतानुसारिणीं, तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नर, स तु सप्तति संख्या वरमाप्नोति सम्पदाय। इति देव्यार्गलास्तोत्रं सम्पूर्णम्। श्री दुर्गार्पणमस्तु। जय मां भगवती। तो ये हमने अगला स्तोत्र का पाठ किया, जिसमें हमने माँ से प्रार्थना की है, रूपम देहि जयम देहि यशो देहि द्विषो जहि, कि हमें आप रूप दो, जय दो, यश दो, हमें विद्यावान बनाओ, लक्ष्मीवान बनाओ, यशस्वी बनाओ, है ना। तो हम जो है अपने कर्मों को सही ढंग से करते हुए सही रास्ते पे हम चलें, तो इसके लिए हम माँ की शक्ति को अपने अंदर इन्वोक करके और हम उन्हीं की शक्तियों को यूज करते हैं अपनी लाइफ में, तो हम उनकी शक्तियों का सदुपयोग करते हुए हम आगे बढ़ते हैं। तो इसके लिए हम माँ से प्रार्थना करते हैं कि हे माँ, आप हमें अपना कवच पहनाएं, एक प्रोटेक्टिव शील्ड हमारे चारों तरफ आप दे दें, ताकि जो है हम बिल्कुल निर्भय होके, निडर होके और जो है हम बिना डरे हम संसार में आगे बढ़ते जाएं। हमारा जीवन जो है वो निरंतर बहुत ही सहज रूप से चलता रहे और सहज रूप से हम अपने कार्यों को संपन्न करते रहें। तो माँ भगवती की जय जयकार करते हुए और मैं योगेंद्र जी को आमंत्रित करती हूँ कि आप आए और कवच का पाठ आप करेंगे। तो आइए योगेंद्र जी, नमस्ते। तीन बार मिल करके। ओम का उच्चारण। एक लंबी गहरी श्वास अंदर लें। एक और श्वास अंदर लें। एक और श्वास अंदर। ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। ॐ। सभी मिल करके दुर्गा कवच का पारायण आरंभ करेंगे। जो साधक निरंतर इस साधना में थे वह इसका पाठ करें, और जो साधक आज हमारे साथ जुड़े हैं नए, वह केवल इसका पारायण, इसको सुनने का अभ्यास करें। ॐ अस्य श्री चण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अग्न्योक्तं मातरो बीजं दिग्बन्ध देवता स्तत्त्वं श्रीजगदं प्रीत्यर्थे सप्तशी पाठें जपेत् विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डे उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतं विप्रं सर्वभूतोपकारकम् देव्या अस्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तं कालरात्रीति महागौरीति चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तेन तानि नामानि ब्रह्माणेव महात्मना। अग्निना देहामानस्तु शत्रुमध्ये गतो रणे विस्मे दुर्गमे चैव भयार्तः शरणं गतः। न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। येस्तु भक्तया स्मृता नूनं तेषां वृद्धि प्रजायते। ये त्वां स्मरन्ति देवेशि। रक्षसेतान् संशया। प्रेत संस्था तु चामुंडा वाराही महिषासना। ऐन्द्री गज समारूढ़ा वैष्णवी गरुड़ासना। महेश्वरी वृषारूढ़ा कौमारी शिखिवाहना। लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना। ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता। इत्येता मातरः सर्वा सर्वयोगसमन्विता। नानाभरणशोभाढ्या नानारत्नोपशोभितः। दृश्यन्ते रत्मारूढ़ा देव्यः क्रोधसमाकुलः। शङ्खं चक्रं गदं शक्तिं हलं च मुसलायुधं। खेटकं तोमरं चैव परशुं पाशमेव च। कुन्तायुधं त्रिशूलं च साङ्गिमाद्युद्धमुत्तमम्। दैत्यानां देहनाशाय भक्तानां भययाय च। धारयन्त्याय युद्धानीतं देवानां च हिताय वे। नमस्ते अस्तु महारौद्रे महाघोर पराक्रमे। महाबले महोत्साहे महाभयविनाशिनी। त्राहि मां देवि दुष्प्रेषे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्री अग्नेयामग्निदेवता। दक्षिणेवतु वाराही नैऋत्यं खड्गधारिणी। प्रतीच्यां वारुणी रक्षी। उदीच्यां पातु कौमारी ईशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेत् तस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षेत् चामुंडा सववाहना। जया मे चाग्रतः पातु विजया पातु पृष्ठितः। अजिता वाम पार्श्वे तु दक्षिणे चापराजिता। शिखामुहोतो निरक्षेम उमा मूर्धिन्विवस्थिता। मालाधरी ललाटे च भ्रुवौ रक्षेद् यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुरोर्मध्ये श्रोतयो द्वारवासिनी। कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्ताना रक्षतु कौमारी कंठदेशे तु चण्डिका। घंटिका चित्रघंटा च महामाया च तालुके। कामाक्षी चिबुकं रक्षेत् वाचां मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिर्कण्ठे नलिकां नलकूबरी। स्कन्धयो खड्गनी रक्षेत् बाहु में वज्रधारिणी। अंबिका चांगुलीषु च नखांशुलेश्वरी रक्षेत् कुक्षो रक्षेत् कुलेश्वरी। स्तनो रक्षेन्महादेवी मनः शोक विनाशिनी हृदय ललिता देवी उदरे शूलधारिणी नाभो च कामिनी रक्षेत् गुह्यं गुह्येश्वरी विंध्यवासिनी जंघे महाबला रक्षेत् सर्वकाम प्रदायिनी गुल्फयोरनृसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तल्वासिनी नखान् कराली च केशां सचैवोर्धकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामासान् अस्ति मेदांसनि पार्वती अन्त्राणि कालरात्रिश्च पीतं च मुकुटेश्वरी पद्मावती पदं कोशे कफे चूडामणिस्तथा ज्वालामुखी ज्वालां भेदा सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायं छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षन् मे धर्मधारिणी प्राणापानो तथा व्यानं उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गंधे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षे नारायणी सदा आयुर्रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भर्यां रक्षतु भैरवी पन्थानां सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीं विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं विवर्जितः कवचेन तु तत्स्वरं रक्ष मे देवी जयंती पापनाशिनी। पदमेकं न गच्छेतु यदि चेच्छुभमात्मना कवचेनावृतो नित्यं यत्र यत्रैव गच्छिते तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमेश्वर्यं तुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मृत्युः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृत पुमान् इदं तु देव्यः कवचं देवानामपि दुर्लभं यः पठ्य प्रयतो नित्यं त्रिसन्ध्या श्रद्धान्वितः देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षतं समग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटका कदायः स्थावरं जाङ्गमेव चैव कृत्रिम चापि यद्विश्वम् अभिचारिणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जल जाश्चोपदेशिकः सहजा कुलजामाला डाकिनी शाकिनी तथा अंतरिक्ष घोरा डाकन्यश्च महाबलः ग्रहभूत पिशाचश्च यक्ष गंधर्व राक्षसा ब्रह्म राक्षस वेतालः कुष्माण्डाभैर्वाद्यः नश्यन्ति दर्शनातस्य कवचे हृदय संस्थिते। मानोन्नति भवेद राज्ञेस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यवत् भूमण्डलं धत्ते सशैलवनकाननं तावनिष्ठा तव तिष्ठति मेदयन्तं सन्तति पुत्र पौत्र की देहान्ते परमं स्थानं यत्सुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता लभते परमं रूपं शिवेन सह मोदते लभते परमं रूपं शिवेन सह मोदते लभते परमं रूपं शिवेन सह मोदते। इति देव्याः कवचं संपूर्णम। आई हुई ऊर्जा को धारण करें, कुछ समय के लिए मौन अवस्था में बैठें, आंखें बंद रखें। या देवी सर्वभूतेषु महामहागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। माँ महागौरी का आज अष्टमी का दिन, माँ की पूर्ण कृपा आपके ऊपर रहे। हमने मिल करके देवी कवच का पारायण किया और महागौरी के मंत्र का उच्चारण किया। इसी अवस्था में बैठ करके हम 3 बार लंबे गहरे स्वरों में ओम का उच्चारण करेंगे और उसके बाद तंत्रोक्तम देवी सूक्तम का पाठ करेंगे। लंबे गहरे श्वास, बिल्कुल गहरा लंबा श्वास जितना आप ले सकते हैं उतना लंबा गहरा श्वास लीजिए और एक बार श्वास के साथ बड़ा गहरा लंबा ओम। ओम। फिर से गहरा श्वास अंदर। फिर से एक श्वास अंदर लें। ओम नमो देवे महादेवे शिवाय तत् नमः। नमः प्रकृत्ये भद्राये नित्यः प्राणतः संतामः। रौद्रे नमो नित्ये गौर्कीर्धे धत्रेये नमो नमः। जेत्यश्चान्ये चेन्द्ररूपेणे सुखाये स्तत् नमः। कल्याण्ये प्राणतः वृद्ध्ये सिद्ध्ये कुर्मो नमो नमः। नैऋत्ये भूभृतं लक्ष्म्ये सर्वाण्ये ते नमो नमः। दुर्गये दुर्गपाराये साराये सर्वकारण्ये ख्यात्ये तदेव कृष्णाये धूम्राये स्तत् नमः। अतिसौम्यातिरौद्राये नतास्त्ये नमो नमः। नमो जगत्प्रत्यष्ठ्याये देव्ये कृत्ये नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्याभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु। निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै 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 सर्वभूतेषु तस्यै नमस्तस्यै नमस्तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु त्रुटिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु पूर्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रायाणमधिष्ठात्री भूतानां चाखिलेषु या भूतेषु तस्यै व्यापृदेव्यै नमो नमः। चित्तिरूपेण या कृतस्ते द्वायाप्या स्थिता जगता। नमस्तस्यै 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 नमो नमः। स्तुता शूरः पुरमिष्ठ्याश्रितः सुरेन्द्रण दिनेषु सेविता करोतु सा न शुभहेतुईश्वरी शुभानि भद्राण्यानि भवन्तु चापदः या साम्प्रतं चोद्वदेत्याप्ते सम्माभिरसः च सुरेन्नमस्यस्ते या च स्मृता तत्क्षणमेव हन्ति नः सर्वपदो भक्ति विनम्र मूर्तिभिः इति तंत्रोक्तं देवी सूक्तं समाप्तम्। ओम या देवी शक्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा सर्वभूतेषु बुद्धि रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वधा नमोस्तुते। हे माँ, हमने आपका दुर्गा कवच पारायण किया। ना हम मंत्र जानते हैं, ना क्रिया जानते हैं, ना उपासना विधि जानते हैं। हमारे करने में, हमारे पढ़ने में कोई त्रुटि हो हमें क्षमा करना माँ। आप हमारा यह विद्या, यह जो पारायण हमने किया, इसे स्वीकार करें और हमेशा अपनी कृपा हमारे ऊपर बनाए रखें। ओम। सुमन जी। धन्यवाद योगेंद्र जी। या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। बार बार प्रणाम करते हैं हम, जो हमारे अंदर शक्ति स्वरूपा है। इन सब रूपों में जो अभी हमने देखा, इन सब रूपों में हमारे अंदर विद्यमान है। हम किस रूप को अपने अंदर चाहते हैं तो उसी का स्मरण करेंगे। तो शक्ति को हम अपने अंदर चाहते हैं कि शक्ति जो है वो हमारे सारे जो कष्ट हैं उन सबको दूर करे, जो हमारे संचित कर्माज हैं, प्रारब्ध कर्माज हैं, जो भी हमारे कर्माज हैं उन सब का वो नाश करके, उनको सबको जलाकर भस्म करके और हमें सही रास्ता दिखाएं, तो हमारे कष्टों को दूर करे। उसके लिए माँ भगवती के 32 नेम्स हैं, 32 नामों का हम उच्चारण करेंगे। ओम दुर्गा दुर्गति शमनी दुर्ग पदवी निवारिणी दुर्ग मछेंदनी दुर्ग साधिनी दुर्ग नाशिनी दुर्ग तो द्वारिणी दुर्ग निहंतरी दुर्ग मापहा दुर्गम ज्ञानदा दुर्ग दैत्य लोक दवानला दुर्गमा दुर्गमालोका दुर्गमात्म स्वरूपिणी दुर्गमापदा दुर्गम विद्या दुर्गमाश्रिता दुर्गम ज्ञान संस्थाना दुर्ग मध्यान्ह भासिनी दुर्गमोहा दुर्गमगा दुर्गमात्म स्वरूपिणी दुर्गमा सुसहंतरी दुर्गमायुध धारणी दुर्गमांगी दुर्गमता दुर्गम्या दुर्गमेश्वरी दुर्ग भीमा दुर्ग भामा दुर्ग भा दुर्गधारिणी। ओम श्री दुर्गार्पणमस्तु। माँ भगवती से क्षमा याचना करते हैं कि हमारे इस पाठ में जो भी त्रुटि हुई है या जो भी हमने जाने अनजाने में किसी का दिल दुखाया हो या जो भी पाप हमसे हुआ है तो उसके लिए भी हम क्षमा चाहते हैं। ओम आह्वान न जानामि न जानामि विसर्जनम पूजा चैव न जानामि क्षम्यता परमेश्वरी मंत्रहीनम क्रियाहीनम भक्तिहीनम सुरेश्वरी यत् पूजितं मया देवी परिपूर्ण तदस्तु मे। अज्ञानाद् विस्मृते भ्रान्तया ननोदिकं कृतं तत्सर्व क्षमतां देवी प्रसीद परमेश्वरी। गुह्यति गुह्य गोप्त्री त्वं घृणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। नमस्ते देवी देवेशी नमस्ते सिद्धप्रदे नमस्ते जगतां धातरी नमः सर्वहितार्थाय जगदाधार हेत्वी। साष्टांग्यों प्रणामस्तु प्रयत्नेन मया कृत। ओम अम्बे अंबिके अंबालिके नैमा नैति कश्चन सशस्त्र सबका सुखदे काम काम पेलवासिनी। ॐ श्री दुर्गार्पणमस्तु। ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रशनिराहुकेतवे सर्वे ग्रहा शान्तिकरा भवन्तु। सर्वे ग्रहा शान्तिकरा भवन्तु। ॐ अस्तु मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। सर्वेषां शान्तिर्भवतु, सर्वेषां स्वस्तिर्भवतु, सर्वेषां मङ्गलं भवतु, सर्वेषां पूर्णं भवतु। लोका समस्ता सुखिनो भवन्तु। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ शान्ति शान्ति शान्ति। दोनों हाथों को मसलें, हाथों को अपने चेहरे पे रखें, ऊर्जा को महसूस करें, आंखें खोलें, हथेलियों को देखें, अपने हाथ जगन्नाथ धरती माता को प्रणाम करें, आत्म तत्व को प्रणाम करें, माँ भगवती को प्रणाम करें और अपने हाथों की ऊर्जा को पूरे शरीर पे घुमाएं। माँ भगवती की सभी पे बहुत कृपा रहे, सभी स्वस्थ रहें, मस्त रहें और व्यस्त भी रहें, और सबका मन शांत रहे और सब अपने जीवन में जो भी हासिल करना चाहते हैं वो सब वो कर पाएं। सबके रास्ते सुगम हों, सरल हों, सहज रूप से चलते रहें। तो एक दूसरे को सहयोग देते हुए हम सब देवी माँ की कृपा को पाते रहेंगे एक साथ मिलकर। जय माता की। आपका बहुत बहुत धन्यवाद आज यहाँ पर आने के लिए और सबके साथ मिलके माँ भगवती का ध्यान करने के लिए। Thank you so much. जय माता की। Thank you so much. जय माता दी। जय माता। आप चाहें तो कुछ देर इसी स्थिति में बैठकर और माँ भगवती की ऊर्जा को अपने अंदर महसूस करें और उसे धारण करें। जय माता की।